भागवतम प्रथम स्कंध अथ एकादशाध्याय सूत उवाच आनर्तांस उपव्रज्य सिद्धांजनपदान स्वकान दद्नो दर वरम तेषां विषादं संयमन्निव स उच्चकासे धवलो दरो दरो प्युर्यो क्रमस्याधरसोणसोणिमा दद्मायमानः करकञ्ज संपुटे यथाब्जखण्डे कलहंस उत्स्वनः तमुपसृत्य निदनं जगद्भयभयावहं प्रत्युद्युष प्रजः सर्वा भ्रतृदर्शनलालसः तत्रोपनीतवलयो रविर्दीपमिबादृतः आत्मा रामं पूर्णकामं निज लाभेन नित्यदा प्रत्युत्फुल्ल मुखः प्रोचुर हर्ष गद्गदया गिरा पितरं सर्वसुहृद मवितारमिबार्भकः नतास्मते नाथ सदाङ्घ्रि पङ्कजं विरिञ्च वैरिञ्च्य सुरेन्द्र वन्दितं परायणं क्षेममिहेच्छतां परां न यत्र कालः प्रभवेत् परः प्रभु भवायनस्तं भव विश्वभावन् त्वमेव माता त्वसुहृत् पतिः पिता त्वं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूम अहो सनाथा भवता स्म यद्वयं त्रैविष्ट्यपानापि दूरदर्शनं प्रेमस्मितास्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं जर्हुं भुजाक्षापससारभो भवान् कुरोन्मधून्वाथ सुहृद्दिदृक्षया तत्राब्दकोटिप्रतिमः क्षणो भवेत् रविं विनाक्ष्णोरिव नस्तवाच्युत इति चोदीरिता वाचः प्रजानां भक्तवत्सलः शृण्वानोऽनुग्रहं दृष्ट्वा वितन्वन् प्राविशत् पुरीं मधुभोज दशार्हारः कुकुरान्धकवृष्णिभिः आत्मातुल्यवलिर्गुप्तं नागैर्भोगवतीमिव सर्वतुर्सर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्भृतपद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैः रन्तः प्रतिहतातपाम् सम्मार्जिता महामार्ग रथ्यापणकचत्वरां सिक्तं गन्धजलैरुक्तं फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि गृहाणां च दद्यक्षतफलिक्षुभिः अलङ्कृतां पूर्णकुम्भैर्बलिर्भिर्ध्रुपदीपकैः निशम्य पृष्ठमायान्तं वसुदेवो महामनः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च साम्बो जाम्बवतीसुतः प्रहर्षवेगोच्छ सीत शयनासनभोजनः बारणेन्द्रं पुरस्कृत्य ब्राह्मणैः स सुमङ्गलैः शङ्खतूर्यनिनादेन ब्रह्मघोषेण चादृतः प्रत्युज्जग्मुरथिहृष्टः प्रणयागतसाध्वसः वारमुख्याश्च सतसो यानैस्तद्दर्शनोत्सुकः लसत्कुण्डलनिर्भात कपोलवदनश्रियः नटनर्तकगन्धर्वः सूतमाघधवन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथाभिद्युपसङ्गम्य सर्वेषां मानमाधदे प्रह्वाभिपादनाश्लेष्य करस्पर्शास्मितक्षणैः आश्वास्य चास्वपाकेभ्यो वरैश्चाभिमतेर्विभुः स्वयं च गुरुभिर्विप्रहि सदारेहि स्थवीरत्रपि स्वयं च गुरुभिर्विप्रहि सदारेहि स्थवीरैरपि आसीर्भिर्युज्यमानो नै वन्देभिश्चाविसत्पुरं राजमार्गं गते कृष्णे द्वारकायः कुलस्त्रियः हर्माण्यरुरुहुर्विप्र तदीक्षणमहोत्सवः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हि द्विषः
श्रियो धामांगमच्युतम श्रियो निवासो यश्यारह पानपात्रं मुखं दृशां बाहवो लोकपालानां सारंगाणां पदांबुजं सीता तपत्रव्य जनैरुपस्कतः प्रशूनवर्षैरभिवर्षितः पति इसंगवासावनमालया बभौ घनो यथार्कोडुपचाप वैद्युतेः प्रविष्टस्तु गृहं पित्रुः परिसक्तः स्वमातृभिः बवन्दे शिरसा सप्त देवकी प्रमुखा मुदा तहा पुत्र मंकमारो व्यस्नेह स्नुत पयोधरः हर्ष विवलितात्मानः शिशे चूर्णेत्र जैर्ज्वलैः अथा विशत् स्वभवनं सर्व काममनुत्तमं प्रसादायत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं पोष्य गृहानुपागतं विलोक्य संजात मनो महत्सवः उत्तस्थुरारात् सहसासनाशयात् साकं व्रतैर्वीडितलोचनाननः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावः परिरेभिरेपतिं निरुद्धमप्यास्रवदम्बुनेत्रयोर्विलज्जतीनां भृगवर्य वैक्लवात् यद्यप्यसौ पार्श्वगतोरहो गतस्तथापि तस्रांघ्रिजुगं नवं नवं पदे पदे का विरमेत तत्पदाच चलापि यच्छीर्न जहाति गर्हिचि एवं नृपाणां क्षितिभारजन्मना मक्षोहिणीभिः परिवृत्त तेजसां विधाय वैरां स्वसनो यथानलम् मिथो बधेनोपरतो निरायुधः स एष नरलोकेऽस्मिन् नवतीर्ण स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावापि सुनामलवल्गुहा स व्रीडावलोकनिहतो मदनोऽपि यासां संमूह्य चापमजहात् प्रमदोत्तमास्ता यस्येन्द्रियं विमथितं कुहकैर्न सेकुः तमयं मन्यते लोको या संगमपि संगिनम् आत्मोऽप्यमन्यमनुजं व्याप्रेण्वानां यतो बुधः आत्मोऽप्यमन्यमनुजं व्याप्रेण्वानां यतो बुधः एतदीश नमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मास्थैर्यथा बुद्धिस्तदाशया तं मे नीरे बलामूढः स्तैनं चानुव्रतं रः अप्रमाणविदो भर्तु ऋश्वरं मतयो यथा इति श्रीमद्भागवते महापुराणे पारमहंसां संहितायां प्रथमस्कन्दे नैमिषारण्याख्याने श्रीकृष्णद्वारकाप्रवेशो नामेकादशोऽध्यायः।